ॐ अथ गुरुकीलकम्। शिव उवाच। पुरा सनत्कुमाराय दत्तमेतन्मया नगा संवर्ताय ददौ तच्च सा चान्यस्मै ददौ च तत्। सर्वत्र चण्डीस्तोत्रस्य प्राचुर्येण महीतले ब्रह्मकाण्डः कर्मकाण्ड स्तन्त्रकाण्डश्च सर्वधा अबुत्प्रतिहतोऽनेन शीघ्रसिद्धिप्रदायिना। तदा तेषां च सार्थक्यं कर्तुकामेन भूतले दानप्रतिग्रहाख्येन मन्द्रोऽयं कीलितो मया। दानप्रत्यग्रहाख्यं यत् तत्कीलकमुदाहृतम् तदारभ्य च मन्द्रोऽयं कीलकेनासकीलितः। न सर्वेषां भवेत् सिद्ध्यै ये कीलकपराङ्मुखाः। ये नराः कीलकेनेमं जपन्ति परया मुधा तेषां देवि प्रसन्नास्य ततः सर्वाः समृद्धयः। त्वत्प्रसूतः त्वधाज्ञप्तः त्वद्वासः तत्परायणः त्वन्नामचिन्तनपरः अहं त्वधर्ते नियोजितः। मयार्जितमिदं सर्वं तव स्वं परमेश्वरी। राष्ट्रं बलं कोशगृहं सैन्यमन्यच्च साधनं त्वदीनं करिष्यामि यत्रार्थे त्वं नियोक्ष्यसि। तत्र देवि सदा वर्ते तवाज्ञामेव पालयन्। इति सञ्चिन्त्य मनसा स्वार्जितानि धनानि च कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहिता समर्पयेन्महादेव्यै स्वार्जितं सकलं धनं। राष्ट्रं बलं कोशगृहं नवं यद्यदुपार्जितम् अस्मिन् मासि मया देवी तुभ्यमेतत् समर्पितम्। इति ध्यात्वा ततो देव्याः प्रसादात् प्रतिगृह्य च विभज्य पञ्चधा सर्वं त्रंस्यान् स्वार्थं प्रगत्पयेद्। देवपित्रतिथीनाश्च क्रियार्थं त्वेकमादिशेद्। एकांशं गुरुवे दद्यात् तेन देवी प्रसीदति। तस्य राज्यं बलं सैन्यं कोशः साधु विवर्धते। नानारत्नाकरः श्रीमान् यथा पर्वणि वारिधिः। ज्ञात्वा नवाक्षरं मन्त्रं जीवब्रह्मसमाश्रयं तत्त्वमस्यादिवाक्यानां सारं संसारभेषजं। सप्तशत्याख्यमन्त्रस्य यावज्जीवमहं जपं कुर्वन् यातो न प्रमादं प्राप्नुयामिति निश्चयं। कृत्वा प्रारभ्य कुर्वीत कुर्वाणो विनश्यति। नाहं ब्रह्म निराकुर्यां मा ब्रह्म निराकरोत्। अनिराकरणं मेस्तु अनिराकरणं मम। इति वेदान्तमूर्धन्ये छान्दोग्यस्य प्रभञ्जनात् प्रारभ्य तत्परित्यागो न तस्याश्रेयसे मतः। न ब्रह्मवित्कुले तस्य जायते च कदाचन न दारिद्र्यं कुले तस्य यावत् स्थावस्यति मेदिनी। प्रतिसंवत्सरं कुर्यात् शारदं वार्षिकं तथा तेन सर्वमवाप्नोति सुरासुरसुदुर्लभम्। अन्यच्च यद्धेत् कल्याणं जायते तत्क्षणे क्षणे। सत्यं सत्यमिदं सत्यं गोपनीयं प्रयत्नतः। पुत्राय ब्रह्मनिष्ठाय पित्रादेयं महात्मना। अन्यथा देवता तस्मै शापं दध्यान्न संशयः। इति गुरुकीलकं सम्पूर्णम्। ॐ नमः चण्डिकादेव्यै नमः।